ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. అష్టోభుజాంగీం మహిషస్య మర్దినీం శశంఖచక్రాం శరశూలధారిణీం తాం దివ్యయోగీం సహజాతవేదసీం దుర్గాం సదా శరణమహం ప్రపద్యే. దుర్గాం సదా శరణమహం ప్రపద్యే. చాప్టర్ నంబర్ 7, దుర్గా సప్తశతి. ఋషిరువాచ ऋषिरुवाच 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 आज्ञप्तास्ते ततो दैत्याश् आज्ञप्तास्ते ततो दैत्याश् आज्ञप्तास्ते ततो दैत्याश् आज्ञप्तास्ते ततो दैत्याश् चण्डमुण्डपुरोगमाः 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 चतुरङ्गबलोपेता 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 ययुरभ्युद्यतायुधाः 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 ददृशुस्ते ततो देवीम् ददृशुस्ते ततो देवीं ददृशुस्ते ततो देवीं ददृशुस्ते ततो देवीम् ईषद्वासां व्यवस्थिताम् ईषद्धासां व्यवस्थिताम् ईषद्धासां व्यवस्थिताम् ईषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्र सिंहस्योपरि शैलेन्द्र सिंहस्योपरि शैलेन्द्र सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने शृङ्गे महति काञ्चने शृङ्गे महति काञ्चने शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुम् ते दृष्ट्वा तां समादातुं ते दृष्ट्वा तां समादातुं ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यताः उद्यमं चक्रुरुद्यताः उद्यमं चक्रुरुद्यताः उद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास् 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 तथान्ये तत्समीपगाः तथान्ये तत्समीपगाः तथान्ये तत्समीपगाः तथान्ये तत्समीपगाः ततः कोपं ततः कोपं चकारोच्छैर् ततः कोपं चकारोच्छैर् ततः कोपं चकारोच्छैर् अम्बिकातानरीन् प्रति अम्बिकातानरीन् प्रति अम्बिकातानरीन् प्रति अम्बिकातानरीन् प्रति कोपेन चास्या वदनम् कोपेन चास्या वदनं कोपेन चास्या वदनं कोपेन चास्या वदनं मषीवर्णमभूत्तदा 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 भ्रुकुटीकुटिलात्तस्या भ्रुकुटीकुटिलात्तस्य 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 ललाटपलकादृतम् ललाटफलकादृतं ललाटफलकादृतं ललाटफलकादृतम्
काळीकराळवदना काळीकराळवदन काळीकरालवदन काळीकरालवदन विनिष्क्रान्तासि पाशिनी विनिष्क्रान्तासि पाशिनी विनिष्क्रान्तासि पासिनी विनिष्क्रान्तासि पासिनी विचित्रकट्वाङ्गधरा विचित्रखट्वाङ्गधरा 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 नरमाला विभूषणा नरमाला विभूषण नरमाला विभूषण नरमाला विभूषण द्वीपि चर्मपरिधाना द्वीपि चर्म परिधान द्वीपि चर्म परिधान द्वीपि चर्म परिधान शुष्कमांसाति भैरवा शुष्कमांसाति भैरवा शुष्कमांसाति भैरवा शुष्कमांसाति भैरवा अतिविस्तारवदना अतिविस्तारवदन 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 जिह्वाललनभीषणा जिह्वाललनभीषण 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 निमग्ना रक्तनयना निमग्ना रक्तनयना निमग्ना रक्तनयना निमग्ना रक्तनयना नादापूरितधिङ्मुखा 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 सा वेगेनाभिपतिता सा वेगेनाभिपतिता सा वेगेनाभिपतिता सा वेगेनाभिपतिता घातयन्ती महासुरान् घातयन्ती महासुरान् घातयन्ती महासुरान् घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् सैन्ये तत्र सुरारीणां सैन्ये तत्र सुरारीणां सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् अभक्षयत तद्बलम् अभक्षयत तद्बलम् अभक्षयत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राह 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 योधघण्टासमन्वितान् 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 समादायैकहस्तेन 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 मुखे चिक्षेपवारणान् मुखे चिक्षेपवारणान् मुखे चिक्षेपवारणान् मुखे चिक्षेपवारणान् तथैव योधं तुरगै तथैव योधं तुरगै तथैव योधं तुरगै तथैव योधं तुरगै रथं सारथिना सह रथं सारथिना सह रथं सारथिना सह रथं सारथिना सह निक्षिप्य वक्त्रे दशनैः निक्षिप्य वक्त्रे दशनैः निक्षिप्य वक्त्रे दशनैः निक्षिप्य वक्त्रे दशनैः
चर्वयन्त्यतिभैरवम् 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 एकं जग्राह केशेषु एकं जग्राह केशेषु एकं जग्राह केशेषु एकं जग्राह केशेषु ग्रीवायामथ चापरम् ग्रीवायामथ चापरम् ग्रीवायामथ चापरम् ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यम् पादेनाक्रम्य चैवान्यम् पादेनाक्रम्य चैवान्यम् पादेनाक्रम्य चैवान्यम् उरसान्यमपोतयत् उरसान्यमपोतयत् उरसान्यमपोथयत् उरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि तैर्मुक्तानि च शस्त्राणि तैर्मुक्तानि च शस्त्राणि तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः महास्त्राणि तथा सुरैः महास्त्राणि तथा सुरैः महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा मुखेन जग्राहरुषा मुखेन जग्राहरुषा मुखेन जग्राहरुषा दशनैर्मथितान्यपि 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 बलिनां तद्बलं सर्वम् बलिनां तद्बलं सर्वं बलिनां तद्बलं सर्वं बलिनां तद्बलं सर्वम् असुराणां दुरात्मनाम् असुराणां दुरात्मनाम् असुराणां दुरात्मनाम् असुराणां दुरात्मनाम् ममर्दा भक्षयच्छान्यान् ममर्दा भक्षयच्छान्यान् ममर्दा भक्षयच्छान्यान् ममर्दा भक्षयच्छान्यान् अन्यांश्चाताडयत्तदा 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 असिना निहताः केचित् असिना निहताः केचित् असिना निहताः केचित् असिना निहता केचित् Yeah, nihataha visargam followed by a k. So ik sound needs to come. Asina nihatah kechit असिना निहताः केचित् असिना निहताः केचित् असिना kechit. Sorry. असिना निहताः केचित् केचित् कट्वाङ्गताडिताः केचित् खट्वाङ्गताडिताः केचित् खट्वाङ्गताडिताः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा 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 दन्ताग्राभिहतास्तथा दन्ताग्राभिहतास्तदा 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 क्षणे तथा right दन्ताग्राभिहतास्तथा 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 क्षणेन तद्बलं सर्वम् क्षणेन तद्बलं सर्वं
क्षणेन तद्बलं सर्वं क्षणेन तद्बलं सर्वम् असुराणां निपातितम् असुराणां निपातितम् असुराणां निपातितम् असुराणां निपातितम् दृष्ट्वा चण्डोऽभिदुद्राव दृष्ट्वा चण्डोऽभिदुद्राव दृष्ट्वा चण्डोऽभिदुद्राव दृष्ट्वा चण्डोऽभिदुद्राव तां काळीमतिभीषणाम् तां काळीमतिभीषणां तां काळीमतिभीषणां तां काळीमतिभीषणाम् शरवर्षैर्महाभीमैर् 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 भीमाक्षीं तां महासुरः भीमाक्षीं तां महासुरः भीमाक्षीं तां महासुरः भीमाक्षीं तां महासुरः छादयामास चक्रैश्च छादयामास चक्रैश्च छादयामास चक्रैश्च छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः मुण्डः क्षिप्त मुण्डः क्षिप्तैः सहस्रशः मुण्डः क्षिप्तैः सहस्रशः मुण्डः क्षिप्तैः सहस्रशः. Here, mundaha, the visargam is explicitly said because it is followed by the letter ksha. So it becomes mundaha kshiptaish sahasrashaha. The visarga followed by sa becomes is again. That's the reason we are pronouncing it as mundaha kshiptais sahasrashaha as opposed to mundashiptaish. So if it was a normal some other akshara, we would have just gone like mundashiptaish sahasrasha. But since ksha is there, we are pronouncing it. Okay, Guruji. तानि मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि तानि चक्राण्यनेकानि तानि चक्राण्यनेकानि तानि चक्राण्यनेकानि विषमानानि तन्मुखम् विषमानानि तन्मुखम् विषमानानि तन्मुखम् विषमानानि तन्मुखम् बभुर्यथार्कबिम्बानि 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 सुबहूनि गणोधरम् सुबहूनि घनोदरम् सुबहूनि घनोदरम् सुबहूनि घनोदरम् ततो जहासातिरुषा ततो जहासातिरुषा ततो जहासातिरुषा ततो जहासातिरुषा भीमं भैरवनाधिनी भीमं भैरवनादिनी भीमं भैरवनादिनी भीमं भैरवनादिनी काळीकराळवदना काळीकरालवदना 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 दुर्दर्शदशनोज्ज्वला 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 उत्थाय च महासिंहम् उत्थाय च महासिंहम् उत्थाय च महासिंहम् उत्थाय च महासिंहम्. So generally for the chandas to stay, it is pronounced as Uttaya cha Mahasim Hamdevi Chandamadhavat. That's how it goes. Okay, Guruji. उत्थाय च महासिंहं देवी Chandamadhavat. हम देवी चण्डमधावत् उत्थाय च महासिंहं देवी चण्डमधावत्
उत्थाय च महासिंहं देवी चण्डमथावत्. So in the book, we have colored it differently, right? And we have given sim and hum separately, right? Yes, Guruji. Okay. गृहीत्वा चास्य केशेषु गृहीत्वा चास्य केशेषु गृहीत्वा चास्य केशेषु गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् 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 शिरस्तेनासिनाच्छिनत्. So the word may be complex for some. So you have to split it as Shirastenas, then Sinachinat. शिरस्तेनासिनाच्छिनत् शिरस्तेनासिनाच्छिनत् शिरस्तेनासिनाच्छिनत्. So until Tena, you can put a marking or whatever to split the word. Shirastena Sinachinat. Ata Mundobhyadhavattam. अथ मुण्डोऽभ्यधावत्ताम् अथ मुण्डोऽभ्यधावत्ताम् अथ मुण्डोऽभ्यधावत्ताम् दृष्ट्वा चण्डं निपातितम् दृष्ट्वा चण्डं निपातितम् दृष्ट्वा चण्डं निपातितम् दृष्ट्वा चण्डं निपातितम् तमप्यपातयद्भूमौ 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 सा खड्गाभिहतं रुषा सा खड्गाभिहतं रुषा सा खड्गाभिहतं रुषा सा खड्गाभिहतं रुषा हतशेषं ततः सैन्यम् हतशेषं ततः सैन्यं हतशेषं ततः सैन्यं हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम् दृष्ट्वा चण्डं निपातितं दृष्ट्वा चण्डं निपातितं दृष्ट्वा चण्डं निपातितम् मुण्ढं च सुमहावीर्यम् मुण्ढं च सुमहावीर्यं मुण्ढं च सुमहावीर्यं मुण्डं च सुमहावीर्यम्. Just for learning purposes, I gave a gap there. But while during Parayanam, it goes like Mundan Chasu Mahavi. Chasu will become one. Mundan Chasu Mahaviryam. It goes like that. Just for learning, I wanted to highlight that there is a cha there in between Mundam and Su Mahaviryam. Okay, Disho Bheje Bayaturam. दिशो भेजे भयातुरं दिशो भेजे भयातुरं दिशो भेजे भयातुरम्. Shiraschandasya Kali cha. शिरश्चण्डस्य काली च शिरश्चण्डस्य काली च शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च गृहीत्वा मुण्डमेव च गृहीत्वा मुण्डमेव च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासम् प्राह प्रचण्डाट्टहासं प्राह प्रचण्डाट्टहासं प्राह प्रचण्डाट्टहासम्. Make it as praha prachandattahasa mishramabhyetya chandika. ओके गुरुजी. प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकाम् प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकाम् प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकाम्. मया तवात्रोपहृतौ मया तवात्रोपहृतौ मया तवात्रोपहृतौ मया तवात्रोपहृतौ चण्डमुण्डौ महापशु चण्डमुण्डौ महापशु चण्डमुण्डौ महापशु चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भम् युद्धयज्ञे स्वयं शुम्भं युद्धयज्ञे स्वयं शुम्भं
युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि निशुम्भं च हनिष्यसि निशुम्भं च हनिष्यसि निशुम्भं च हनिष्यसि ऋषिरुवाच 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 तावानीतौ ततो दृष्ट्वा तावानीतौ ततो दृष्ट्वा तावानीतौ ततो दृष्ट्वा तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ चण्डमुण्डौ महासुरौ चण्डमुण्डौ महासुरौ चण्डमुण्डौ महासुरौ उवाच काळीं कल्याणी उवाच कालीं कल्याणी उवाच कालीं कल्याणी उवाच कालीं कल्याणी ललितं चण्डिकावचः ललितं चण्डिकावचः ललितं चण्डिकावचः ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च यस्माच्छण्डं च मुण्डं च यस्माच्छण्डं च मुण्डं च यस्माच्छण्डं च मुण्डं च गृहीत्वा त्वमुपागता गृहीत्वा त्वमुपागता गृहीत्वा त्वमुपागता गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके चामुण्डेति ततो लोके चामुण्डेति ततो लोके चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ख्याता देवी भविष्यसि ख्याता देवी भविष्यसि ख्याता देवी भविष्यसि There is Dirgham or Hraswam in your book? There is no dirgham, Guruji. Okay. In my book, Khyata devi bhavishyasi. That's how it was here. okay. Okay. Om Shri Jagadambarpanamastu. Om Shri Jagadambarpanamastu. Om Shri Gurubhyo Namaha. Thank you, Guruji. In one of the shlokas, I think shloka number 20, I have split it for easy purposes and not for easy to chant purposes and not as per Sandhi. Again, over experience. Some may have comments saying that it is not split correctly, but the reason we have split it is for the easy chanting of the learner. So otherwise, we would have split it as Shirastena Asina Chinat, but instead of that, we have gone as Shirastena Sina Chinat. Again, just giving a pause, a little bit pause, so that the word construct comes in place correctly. Thank you. Okay. Okay, Guruji. Thank you.